नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि उदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः श्रीक्षाम्यात्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तश्रीक्षाम्यायः सहनौ यशः सहनौ ब्रह्मवत्सं तदादत्संहिताय उपनिषदं व्याख्यास्यामः पञ्चस्पतिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रथमध्यात्मं सामगागहुमितायिव्यासर्यते तदादिलोकं पूर्वरूपं यौरुत्तररूपम् आकाशसन्धिः वायुसन्धानं विद्यदिलोकम् अथादिज्यौतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपश्यन्तिः वैद्युतसन्धानं विद्यदिज्यौतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्ते वासुत्तररूपम् विद्यासन्धिः प्रवचनसन्धानं विद्यदिविद्यम् अथादिव्यम् मातापूर्वरूपम् विदोत्तररूपम् प्रजासन्धिः प्रजननसन्धानं विद्यदिप्रजम् अथाध्यात्मम् अतराहनपूर्वरूपम् उत्तराहनरूपम् वाक्सन्धिः जिह्वासन्धानं इत्यध्यात्मम् इति भामगादहुंहिताः एव भेदामगादहुंहिता याख्याधा भेदा सन्धीयते प्रजया वसुभिः ब्रह्मवक्षसेन अन्नाद्येन सुवर्गेण लोकेन यत्सन्दसां वृषभो विश्वरूपः सन्धोऽभ्योदमृता सम्बभूव तमेन्द्रो मेधया कृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणघोषोऽसि मेधया विहितः ऋतं मे गोपाय आवदं जीवितं भानातीरमात्मनः वासागुं चिममगावस्य अन्नभागे सर्वदा ततो मे श्रियमावः लोमसां वसुभिस्सहस्राः आमायन्तु ब्रह्मचारिणः स्वाहा यशोदनी सा निस्वाहा वेगमन्दस्य दोषा निस्वाहा तन्भावः प्रविशा निस्वाहा समावः प्रविश स्वाहा तस्मिन् जगत्सभाते निपकापं द्वयमृगे स्वाहा यदा भद्रवचायन्ति यदा मासाहर्जरम् एवं मां ब्रह्मचारिणः नातरायन्तु सर्वतः स्वाहा यदि भद्यत्वा भूर्भुवस्सु हरिदिवा एतास्तिस्रो व्याहृतयः तासामुपस्मैतां चतुर्थे महासमस्य प्रवेदयते महरिरे तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुवायित्यन्तरिक्षं सुमरित्यहो लोकः महित्यादित्यः आदित्येन वाव सर्वे महीयन्ते भूरिति वा भुवा इति वायुः सुमरित्यादित्यः महीति चन्द्रमाः चन्द्रमसा वाव सर्वाणि
महीयन्ते भुवायिति जामानि सुवरति यजोगुंसि महैति ब्रह्म ब्रह्मणामावसर्वे यथा महीयन्ते भूरिति मयि प्राणः भुवैत्यपानः सुवरिति व्यानः महैत्यन्नः अन्येन वावसर्वे प्राणा महीयन्ते तावायेताशतस्रस्रतुन्द्राः शतस्रस्रतस्रो व्याहृदयः कायोनेन सवेद ब्रह्म सर्वेस्मै देवा बलिमावहन्ति तय एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण दारुते ययेषस्तनैवाफलं फले सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते योऽक्षशीर्षकबाले भूरित्यग्नौ प्रतिष्ठते भुवैति वायुः सुवरित्यादित्ये महैति ब्रह्मणे आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मा प्राणानामं मनः आनन्दं शान्ति समृद्धममृतम् इति प्राचीनयोग्योपास्म पृथिव्यन्तरिक्षं द्यौदिशो अन्तर्दिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अराध्यात्मम् प्राणो ज्ञानो वानवुदानः समानः चक्षुश्रोत्रं मनो वाक्तर्गस्नावास्ति मध्या एतदीशायुषिरोषधे कान्तं वा इतगुं सर्वम् कान्तेनैव वाक्तर्गस्पृणोतीति ओमिति ब्रह्म ओमिति इतगुं सर्वम् ओमित्येतदनुकृतिहत्मवाद्योऽश्रावयन्ति ओमिति सर्वाणि गायन्ति ओमिति शस्त्राणि सगुंसन्ति ओमित्यत्पर्यप्रतिगृणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुधानाति ओमिति ब्राह्मण प्रवक्षन्नाः मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अजितयश्च स्वाध्याय प्रवचने च मानुषश्च स्वाध्याय प्रवचने च प्रजाश्च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजानिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवसाराधीनरः तवैति तपोदित्यवो वृष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्निधवः अहं वृक्षशरीरिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वविद्रो वादिनीव स्वतमस्मि द्रविणकुन्दवसतं सुमेधा अमृतोऽशिरः विधिकृतमो वेदान्तमसदं वेदनमोचार्यां देवाधर्ममनुधारुणि सत्यं वद धर्मं चर स्वाध्यायान्नाप्रमदः आचार्य यत्रियन्तनमभक्त्य प्रजाधन्तम् आविहन्तेत्से सत्यान्न प्रपदितव्यं धर्मान्न प्रपदितव्यं कुशलान्न प्रपदितव्यं भोग्यैन प्रपदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रपदितव्यं देवपितृकार्याभ्यान्न प्रपदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्यानि कर्माणि तानि सेवितव्यानि लोकितराणि यान्यस्माकं सुतरितानि तानि नयोपाद्यानि लोकितराणि एकेशात्मश्रेणाहुंसो ब्राह्मणाः येषां वयातनेन प्रबोधितं
कर्तव्यं श्रद्धया ध्येयम् अश्रद्धया ध्येयम् श्रिया ध्येयम् प्रिया ध्येयम् लिया ध्येयम् संविदा ध्येयम् अत यदि ते कर्मविचिकित्सा वा विचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्जिनः युक्ता आयुक्ताः अलुक्षा धर्मकामास्युः यदा ते तत्रवर्तेरन् तदा तत्रवर्तेताः अदाख्यादेषु एतत्र ब्राह्मणाः सम्मर्जिनः युक्ता आयुक्ताः अलुक्षा धर्मकामास्युः यदा ते तेषु वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एष वेदोपनिषत् शासनम् एवमुपादिव्यम् एवमुपैतद्वाक्यम् तन्नो मित्रः संवर्णः तन्नो भवद्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं मृदुमवादिशं सत्यमवादिशं सन्नामागीत् सद्भक्तानमागीत् आवीत् ॐ शान्ति शान्ति शान्तिः